शिवपञ्चाक्षरनक्षत्रमालास्तोत्रम् श्रीमदात्मने गुणैकसिन्धवे नमः शिवाय धामलेशधूतकोकबन्धवे नमः शिवाय नामशेषिता नमद्भवान्धवे नमः शिवाय पामरेतरप्रधानबन्धवे नमः शिवाय कालभीतविप्रबालपालते नमः शिवाय शूलभिन्नदुष्टदक्ष नमः शिवाय मूलकारणाय कालकालते नमः शिवाय पालयाधुना दयालवालते नमः शिवाय इष्टवस्तु मुख्यदानहेतवे नमः शिवाय दुष्टदैत्यवंशधूमकेतवे नमः शिवाय सृष्टिरक्षणाय धर्मसेतवे नमः शिवाय अष्टमूर्तये वृषेन्द्रकेतवे नमः शिवाय आपदद्रिभेदटङ्कहस्तते नमः शिवाय पापहारिदिव्यसिन्धुमस्तते नमः शिवाय पापधारिणे लसन्न ते नमः शिवाय शापदोषखण्डनप्रशस्तते नमः शिवाय व्योमकेशदिव्यभव्यरूपते नमः शिवाय हेममेदिनीधरेन्द्रचापते नमः शिवाय नाम मात्रदग्धसर्वपापते नमः शिवाय कामनैकता न नमः शिवाय ब्रह्ममस्तकावलीनिबद्धते नमः शिवाय जिह्मगेन्द्रकुण्डलप्रसिद्धते नमः शिवाय ब्रह्मणे प्रणीतवेदपद्धते नमः शिवाय जिह्मकालदेहदत्त पद्धते नमः शिवाय कामनाशनाय शुद्धकर्मणे नमः शिवाय सामगानजाय मानशर्मणे नमः शिवाय वर्मणे नमः शिवाय सामजासुराङ्गलब्धचर्मणे नमः शिवाय